कालिका योगिनी स्तोत्रम् ध्यानं श्यामां श्मशाननिलयां करालवदनां शुभम् मुण्डमाला विभूषां तां दिगम्बरीं दयापरम् खड्गकपालधारिणीं रक्तनेत्रां भयङ्करीं वरदाभयहस्तां तां कालिकां योगिनीं भजे। घोरनादप्रियां देवीं भूतप्रेतविनाशिनीं भक्तामुग्रहदात्रीं तामाद्यशक्तिं नमाम्यहम्। विनियोगः ॐ श्रीकालिका योगिनी स्तोत्रस्य ऋषिलेखरञ्जनः अनुष्टुप् श्रीकालिका योगिनी देवता क्रीं बीजम् ह्रीं शक्तिः स्वाहा कीलकं मम सर्वविघ्नरोगदारिद्र्यनाशपूर्वकं सर्वसिद्धिप्राप्त्यर्थे जपे विनियोगः। ॐ क्रीं कालिकायै नमः। अंगुष्ठाभ्यां नमः। करालवदनायै नमः। गर्जनीभ्यां नमः। ॐ क्रीं रक्तनेत्रायै नमः। मध्यमाभ्यां नमः। ॐ क्रीं मुण्डमालिन्यै नमः। अनामिकाभ्यां नमः। श्मशानवासिन्यै नमः। कनिष्ठिकाभ्यां नमः। ॐ क्रीं मुण्डम्बलिन्यै नमः। करतलकरकुष्ठाभ्यां नमः। अङ्गन्यास वदनायै नमः। शिरसे स्वाहा। ॐ ह्रीं श्मशानवासिन्यै नमः। शिखायै वषट्। ॐ ह्रीं मुण्डमालिन्यै नमः। कवचाय दिगम्बर्यै नमः। नेत्रत्रयाय वौषट्। ॐ ह्रीं भयहरिण्यै नमः। अस्त्राय फट्। स्तोत्रम् नमामि त्वां महाकली कालरात्रि सनातनी दैत्यानां मर्दिनीं देवीं भक्तानां हितकारिणी। त्वमेव सृष्टिसंहारस्थिति कारणरूपिणी। त्वमेव परमा शक्तिः परब्रह्म स्वरूपिणी। शरणागतवत्सले देवी विश्वमङ्गलकारिणी। त्राहि मां दुःखसन्तप्तं भवसागरमग्नकम्। रक्तवर्णप्रियां देवीं रुधिरासक्तलोचनां। भीषणां भद्रदां नित्यां कालिकां प्रणमाम्यहम्।
शत्रुनाशकरीं देवीं रोगदारिद्र्यभञ्जिनीम् आयुर्विद्याप्रदां नित्यां सिद्धिदां मोक्षदां शिवा संसिद्धिः ददासि परमेश्वरी लेखरञ्जन विरचितं स्तोत्रं यः पठते नरः तस्य पापं क्षयं याति कालिका प्रीतिदायकम् भुक्तिं मुक्तिं च लभते नात्र कार्या विचारणा कालिकायाः प्रसादेन सर्वसौख्यं लभे ध्रुवम् फलश्रुति इदं स्तोत्रं पठेन् भक्त्या श्रद्धः समन्वितः तस्य गेहे सदा लक्ष्मी तिष्ठेत् कालिकया सह अकालमृत्युनाशश्च ग्रहपीडाविनाशनम् सन्तानसौख्यसम्पत्ति सर्वाभीष्टफलप्रदा होलाष्टके विशेषेण नमावास्यां विशेषतः यः पठेत् श्रद्धायुक्तः तस्य सिद्धिरन संशयः इति श्रीलेखरञ्जनकृतं कालिका योगिनी स्तोत्रं सम्पूर्णम्।